Hari Om, Radhe Krishna. Chanting of the third chapter of Srimad Bhagavad Gita. Arjuna uvacha jayasi chet karmanaste mata buddhir janardhana tat kim karmani gore mam niyojayasi keshava vyamishreneva vakyena buddhim mohayasiva me tadekam vada nishchitya येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येथ कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर. हरि ओम. Radhe Krishna. Radhe Krishna. Chanting of the fourth chapter of Srimad Bhagavad Gita, slokams 1 to 18. अथ चतुर्थोऽध्यायः. श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परं तप स एवायं मया तेभ्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्. अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमाधौ प्रोक्तवानिति. श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परं तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतराघवयः क्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते
मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययं न मां कर्मणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत्। हरि ओम राधे कृष्णा। हरि ओम राधे कृष्णा. Chanting the verses from 19th to 42 of the 4th chapter of Srimad Bhagavad Gita, 19th sloka onwards. Yasya sarve samarambhaः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पंडितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति स्तोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयान् अन्य इन्द्रियाग्निषु जुह्वति सर्वाणीनिन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ
जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेप्येते यज्ञविदः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञाः वितथा ब्रह्मणो मुखे एवं बहुविधा यज्ञाः वितथा ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परं तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैधांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासीनात्मनः छित्त्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम
चतुर्थोऽध्यायः। हरि ओम, राधे कृष्णा। राधे कृष्णा, हरि ओम. Chanting of the 5th chapter of Srimad Bhagavad Gita, 9 slokas. अथ पञ्चमोऽध्यायः. अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितं. श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते. ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते. साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्. यत्साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते. एकं साङ्ख्यं च योगं च य पश्यति स पश्यति. सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः. योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति. योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः. सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते. नैव किञ्चित् करोमीति युक्तो मन्येथ तत्त्ववित्. पश्यन् शृण्वन् स्पृशन् गृह्णन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्. हरि ओम, राधे कृष्णा. Hari Om, Radhe Krishna. Chanting the slokas from the 5th chapter of Srimad Bhagavad Gita, covering from 10th verse to 29th. We'll be completing this chapter, 10th verse onwards. Brahmanyadhaya karmani sangam tyaktva karoti yah lipyate na sa papena padmapatrami vambhasa कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये. युक्तः कर्मफलं त्यक्त्वा शान्तिम् आप्नोति नैष्टिकीम्. अयुक्तः कामकारेण फले सक्तो निबध्यते. सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी. नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्. न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः. न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते. नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः. न चैव सुकृतं विभुः. अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः. ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं. तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्यपुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः. विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पण्डिताः समदर्शिनः. इहैव थैर्जितः सर्गः येषां साम्ये स्थितं मनः. निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः. न प्रहस्येत् प्रियं प्राप्य
नोद्विचेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधो वियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। हरि ओं राधे कृष्ण। हरि ओं राधे कृष्ण. I'll be explaining the 29th verse of the second chapter of Srimad Bhagavad Gita. 29th verse, very important verse where Swamiji beautifully explains to Arjuna. Lord Krishna says to Arjuna, which Swamiji is trying to elaborately explain to all of us. Ascharyavat pashyati kaschidainam ascharyavat vadati tathaiva chanyah आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् someone enam this self आश्चर्यवत् as a wonder pashyati sees tatha similarly eva indeed cha and anyah another आश्चर्यवत् as a wonder vadati speaks anyah another cha and enam this आश्चर्यवत् as a wonder shrunoti hears kaschit someone cha and shrutva hearing api even though enam this na vedha does not know eva at all. One looks upon, Swamiji says, one looks upon the self as a wonder. Similarly another speaks of it as a wonder and another hears it as a wonder. Still another, even though hearing about the self, does not understand it at all. So Adi Shankara Bhagavad-pada begins his bhashya on this verse by saying that the Atma under discussion is not easy to understand. So, although one has to recognize Atma as Brahman, it's not easy and therefore not everyone comprehends it. The cause of this Anatma confusion being universal, everyone is to be sympathized with, Swamiji says. But still the scriptures very clearly and explains only thing, we have to keep our vision broad and slowly remove our ignorance by Antakarna Shuddhi, then the knowledge dawns on us. That's what Swamiji wants to explain. No one is an exception. Like Arjuna got confused and Lord Krishna explained, same way every Jivatma, so Lord Krishna will try to throw the light and make us
understand the whole concept. Only thing, every individual has to do deep prayer if you want to realize that truth. Prayers can do wonders, Swamiji always says. So to give that bright intellect to understand, it's not at all difficult. So start removing the ignorance, the Antakarna Karna Shuddhi. With the Antakarna Shuddhi, you can clearly understand the whole concept that we are that truth, we are that Atma. That's what Swamiji is highlighting. Like Swamiji says, anything that is experienced by us, we can always explain. I am all the sounds, I am all the forms and colors, I am all the smells and source of all smell, and I am all the taste and source of taste. Not only I am that food, I am the one who eats. Swamiji is trying to explain, give us various examples to make us understand. So Swamiji says, I am there means the Atma is present in everything. I am even the one who made the Vedas. I am not merely a reader of the Veda. I am its author. I am the one to be understood by means of the Veda. So Lord clearly explains to us through Veda, I am the one who is the Lord Brahmaji or the entire cosmos. Previously we thought that we were under the rule of the ruler whose law is the rule of Dharma. So the whole universe, Jagat, is that truth and that vision Swamiji is trying to highlight to all of us. This very vision, Darshana of the Atma, the knowledge of Atma, is a wonder, Ascharya. And when we listen to the explanation of this Atma, it is another wonder. To hear that we are the truth of everything, Satyam, is the source of all happiness. Anyone's happiness is a wonder, Parabrahma. Every creature in the world picks up that Ananda, all of which are from the original Ananda, which is that self. So Swamiji is telling Ascharya, it's Ascharya. The teacher explains about that. It is really a wonder when we try to understand. It is Satchit Ananda. Atma is a wonder all the way, it is Satchit Ananda. Swamiji tries to explain. It has created this entire world without undergoing any change. Talking about Atma is itself a wonder because we are talking about something that is not available for words. So that it is infinite and appears as though finite, without undergoing any change, without assuming any particular Nama Rupa is a wonder. All the Nama Rupas are Brahman alone. And that Brahman is we, the Atma. That the teacher can talk like this and get away with it is definitely another wonder. And after listening to the teacher, the guru, the student also wonders for some time. After understanding, it makes it very clear about the concept. So Swamiji says, it is the jiva was bound all along. The bondage is removed, and that freedom from that bondage is moksha. That understanding, that togetherness, that is the greatest fact. So the bondage is removed, and we try to understand the whole concept that freedom is moksha. Freedom from that bondage. So no more that ignorance is gone, and we feel so clear when we try to study the scriptures. That vision makes us free. No more we are bound by our desires, by so many other factors. It is just as though we are playing a role. We are detached the way we do our roles and connected to the infinite. That is the highlighting factor. So Swamiji highlights by saying that to even start the process of self-inquiry is a very big thing. That thought itself comes means it's the grace of the Lord. A certain grace is definitely required. Otherwise, starting is not possible. Just as it requires a lot of horsepower to send water up a hill, so too for a person who has been following to the various questions, the samsara requires his grace, because he is a mumukshu. To know that truth, the devotee, that jiva is keen in knowing. That mumukshutvam makes him understand the whole thing, and the grace and blessings of the Lord automatically comes. That's why Swamiji is highlighting. So it's like a horsepower is required to take the water. Same way, Lord's grace is required for samsari. God's power or grace is very much required to know that truth. So Swamiji says that jiva who gets this thought itself is a wonder, because as Lord Krishna says in further chapters also later, that only very few devotees, because of their punya karma, would like to know that truth and would like to understand the whole concept and come out of this vicious circle
of birth and death. So, with that, with lot of effort, he tries to read the scriptures, the Vedas, and Guru's grace helps him to know the truth, and with that vision, the journey he goes, he can understand the whole concept very clearly. That's what Lord Krishna says to Arjuna and to all jivas also. With every effort, we can understand that ultimate truth. Further, we'll continue the next session. Hari Om, Radhe Krishna.